ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, वास्तुदेवताभ्यो नमः, नागदेवताभ्यो नमः, सर्पेभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वाभ्यो देवीभ्यो नमः, मार्कण्डेयादि अष्टचिरञ्जीविभ्यो नमः, ॐ हनुमते नमः, मङ्गला पिङ्गलादि अष्टयोगिनिभ्यो नमः, महाकाल शनि महामृत्युञ्जयाय नमः। ॐ सुमुखाश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानन। द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेश। बेसी लगे की करबै? 1 किलो। बेसी दै छै, हमरा सब खयबे करबै। दे छिटो। देरिया नहीं होना चाहिए। हाँ, देर। पञ्चदेवताभ्यो नमः। 30 ज्यादा रहै छै। सूर्य पञ्चदेवमा के के हुन्छ? पञ्चदेवमा के के हुन्छ भन्नु त? अच्छा, एखन बढ़ाबऽ के नहि छै। हमरा सबके पंडित सब। ॐ आधारशक्त्यै भूम्यै नमः, ॐ पृथिव्यै नमः। ॐ श्री आधारशक्त्यै भूम्यै नमः, पृथिव्यै दशाङ्गुलम्। ॐ हिरण्यवर्णामरिणीं सुवर्णारजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जात जातो वनस्पतिस्तव वृक्षोत बिल्व तस्य फलानि तपसा नुदन्तु यान्तरा यश्च वै या लक्ष्मीः उपैतु मां देव सखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुतिपाशामलं ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निरुद्धमे गृहात्। सुवर्णां हिमालिनीं सूर्यां हिरण्मयीं लक्ष्मीं। प्रजानां भवसि माता आयुष्मन्तं करो। पूरे जिलामे। माधवीं माधवप्रियं लक्ष्मीं प्रिय सखीं देवीं नमामि अच्युतवल्लभां महालक्ष्मी चिन्मये सर्वशक्ति हृदय प्रचोदयात्। ॐ आधारशक्ते भूम्यै नमः, पृथिव्यै नमः। पुण्डरीकाक्षं सवाह्याभ्यन्तर शुचि। ॐ पुण्डरीकाक्ष पुनातु, पुण्डरीकाक्ष पुनातु, पुण्डरीकाक्षाय नमः। उपाध्यक्ष ठीक रहतै। आत्मा शनि, प्रजा शनि, पशु शनि, लोक शनि, भय शनि, अग्निः प्रजां बहुलां मे करोद्वन्नं पयोरेतो अस्मासु दत्त। अग्निर्देवता पातो देवता सूर्यो देवता।